श्रीभगवानुवाच अनाश्रितः कर्मफलं श्रीभगवानुवाच अनाश्रितः कर्मफलं श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः कार्यं कर्म करोति यः कार्यं कर्म करोति यः स सन्न्यासी च योगी च स सन्न्यासी च योगी च स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः न निरग्निर्न चाक्रियः न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः।